ಕನ್ನಡದ ಸಾಂಸ್ಕೃತಿಕ ಚಾನೆಲ್ ಗುರುವೀರ ಕನ್ನಡ ಬ್ಲಾಗ್. कोटि सूर्यसमप्रभः निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा. ओं गजाननं भूतगणासेवितं सतस्तजम्बुफलसारभक्षितम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजम्. ओं शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये. ओं श्रीलक्ष्मीं क्षीरसमुद्रराजनयां श्रीरङ्गदामेश्वरीं दासीभूतमस्तदेवनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धिभो ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरस्यां वन्दे मुकुन्दप्रियां. ओं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते. ओं वेदानुद्धरते जगन्तिमाते भुवनोत्सृते दैत्यं दाक्षितबलिङ्गलयते क्षेत्रं कौरते पवलस्तं जयते फलं कलयते कारुण्यमात्मते लैच्छामार्भयते दशाकृते कृष्णाय तुभ्यं नमः. ओं भूर्भुवस्सुवः ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्. ओं पञ्चवक्त्रं जटाधारं पञ्चादशविलोचनं सद्योजातानं श्वेतं वामदेवं तु कृष्णकम् अघोरं रक्तवर्णं तत्पुरुषं पीतवर्णं दशबाहुं महाकायं शरणकुण्डलशोभितं पिताम्बरधरं देवं नागेन्द्रोभिधं रुद्राक्षहारसयुक्तं व्याघ्रसर्वोत्तरेकम् अक्षमालाभ्यनागेन्द्रशूलाविनाशनं वीणां नवर्गं बाणं शङ्खचक्रक्रान्तं देवदेवं महादेवं विश्वकर्माणं रामशिवच्युतमूर्वक्त्रं जगद्गुरुं नमस्करोम्यहं भक्त्या भक्तिमुक्तिप्रदायकम्. ओं बुद्धिर्बलं विश्वधर्मनिर्भयत्मर्वद अजाड्यं वक्त्रमत्स्मरणाद्वेत् दक्षिणे लक्ष्मणस्वामी जनकाभ्यां पुरतो मार्गदर्शतं वन्दे रघुनन्दनम्. ओं पूज्याय राघवेन्द्राय सत्यधर्मरताय भजतां कल्पवृक्षाय कामधेनवे. ओं गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः. ओं दीपम् अरिशनचन्दनं पुष्पं धूपं घण्टनादनं नैवेद्यं समर्पयामि. ओं दीपम् अरिशनचन्दनम् अष्टगन्धं धूपं घण्टनादनं नैवेद्यं समर्पयामि. ओं या कुन्देन्दुतुषारहारधवलया शुभ्रवस्त्रान्वितः या वीणावरदण्डमण्डितकरया श्वेतपद्मासनया ब्रह्माच्युतशङ्कर प्रभृतिभिः देवैः सदा पूजिता वन्दिता समां पातु सरस्वती भगवती निःशेषजाड्यापः. ಶ್ರೀದೇವಿ ಮಹಾತ್ಮೆಯ ಮಹಾಗ್ರಂಥವು ಮೂಲ ಚಿದಾನಂದಾವಧೂತರಿಂದ ರಚಿಸಲ್ಪಟ್ಟಿದ್ದು. ಶ್ರೀದೇವಿ ಮಹಾತ್ಮೆ ಶ್ರೀ ಚಿದಾನಂದಾವಧೂತರಿಂದ ರಚಿಸಲ್ಪಟ್ಟಿದ್ದು.